नमस्ते प्रिय प्रेक्षकाः। अत्र चतुर्ग्रह योगनिरूपणमेव अहं करोमि। कल्याणवर्मणः सारावल्याः 17 अध्यायात् समुद्धृतः चतुर्ग्रह योगनिरूपण श्लोकः एव अहमत्र पठामि, भवन्तः शृण्वन्तु। कुलडापति प्रगल्भो सर्पाक्षः नित्यमेवोद्वेगः जातपुरुषोऽवश्यं कुजेन्दुयमभार्गवै सहितः। अत्र श्लोकस्य सारांशः अपि अहं वदामि। श्लोकस्मिन् जातः नरः कुलडापतिः भवति। कुलानि अडति इति कुलडा वेश्यास्त्री इत्यर्थः। सः कुलडायाः पतिः भवति, वेश्यास्त्रीपतिः भवति इत्यर्थः। पुनः सः प्रगल्भः भवति, सः प्रागल्भ्यवान् भवति इत्यर्थः। पुनः सः सर्पाक्षः भवति, सर्पस्य अक्षिणी इव अक्षिणी यस्य सः सर्पाक्षः, सः सर्पनेत्रः भवति इत्यर्थः। पुनः सः नित्यमेव उद्वेगः भवति, सः नित्योद्वेगी भवति इत्यर्थः। इत्थम् अस्य योगस्य फलत्वं समीचीनरीत्या आचार्येण न कृतमस्ति। धन्यवादः।